ऋणहरणगणेशैस्तोत्रं कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरं षडाम्नायसमायुक्तं पप्रक्षनगकन्यका पार्वतीवाच देवेश परमेशान सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वदसाम्प्रतम् श्रीशिवः सम्यक् पृष्टं त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानावधारय ॐ अस्य श्रीऋणहरणमहागणपतिस्तोत्रमन्त्रस्य सदाशिव ऋषिः अनुष्टुप्छन्दः श्रीऋणहरणमहागणपतिर्देवता बीजम् गा सकते हैं गौम के लक्ष्म मामा जपे भी नहीं होगा ओम गणेशा अंगुष्ठा अभ्याम नमः ओम रिणान चिंदी तर्जनी अभ्याम नमः ओम वरेंद्रम अध्यामा नमः हुम अनामिका अभ्याम नमः नमः कनिष्ठिका नमः फट्कर्तलकरपृष्ठाभ्यां नमः ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवं पञ्चपूजाः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्डकसिप्पादीनां वधार्ते विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशम करो तो मे महिष्य बधे दिव्या गणनाथ प्रपूजि सदैव पार्वती पुत्र ऋणनाशम करो तो मे तारक बधा पूर्व कुमारेण प्रपूजि सदैव पार्वती पुत्र ऋणनाशम करो तो मे भास्करेण गणेशो ही पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमेरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुनीयात् भूतप्रेतपि साचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे वधार्ते विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमेरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं लक्षमावर्तनात् सम्यक् वाञ्छितं फलमापुनीयात् भूतप्रेतपि साचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पुत्रः ऋणनाशं करोतु मे हिरञ्जकसिप्वादीनां वधार्ते विष्णुनार्चितः सदैव पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पुत्रः ऋणनाशं करोतु मे तारकस्य बधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणना शङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणना शङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यक् वाञ्छितं फलमापुनीयात् भूतप्रेतपि नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकसिप्पादीनां वधार्ते विष्णु सदैव पार्वती पुत्रा ऋणनाशं करो तुमे महिषस्य वधे देव्या गणाथा प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करो तुमे तारकस्य वधात पूर्वम कुमारेण प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुन्यात् भूतप्रेतपि नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पुत्रः ऋणनाशं करोतु मे हिरण्यकसिप्वादीनां वधार्ते विष्णुनार्चितः सदैव पुत्रः ऋणनाशं करोतु मे महिष्य बधे दिव्या गणनाथ प्रपूजि सदैव पार्वती पुत्र ऋणनाशं करो तो मे तारक बधा कुमारेण प्रपूजि सदैव पार्वती पुत्र ऋणनाशं करो तो मे भास्करेण गणेशो हि पूजित स्वसीद सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमेरितं सहस्रावर्तनात् सम्यक् षणमासं प्रियतां व्रजेत् ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुन्यात् भूतप्रेतपिसाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वम् शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकसिप्पादीनां वधार्ते विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशम करो तुमे तारकस्य बधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशम करो तुमे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशम करो तुमे शशिना कांति वृद्ध्यर्थम पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनासनम् एकवारं पठेन्नित्यम् वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमेरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं लक्षमावर्तनात् सम्यक् वाञ्छितं फलमापुनीयात् भूतप्रेतपि साचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशम करो तुमे हिण्यकशिप्वादीना वधाते विष्णुनार्चि सद पार्वती पुत्र ऋणनाशम करो तुमे महिषस्य से बधे दिव्या गणनाथ प्रपूजि पार्वती पुत्र ऋणनाशम करो तुमे तारकस्य बधात् पूर्वम् कुमारेण प्रपूजि सदैव पार्वती पुत्र ऋणनाशं करो तो मे भास्कर गणेशो हि पूजित स्विद्ध सदैव पार्वती पुत्र ऋणनाशं करो तो मे शशिना कावृद्ध्यथ पूजि गणनायक सदैव पार्वती पुत्र ऋणनाशङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुन्यात् भूतप्रेतपि नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकसिप्दीनां वधार्ते विष्णुनार्चितः सदैव पार्वती पुत्र ऋणनाशं करो तो मे महिष्य बधे दिव्या गणनाथ प्रपूजि सदैव पार्वती पुत्र ऋणनाशं करो तो मे तारक बधा पूर्व कुमारेण प्रपूजि सदैव पार्वती पुत्र ऋणनाशं करो तो भास्कर गणेशो हि पूजित स्विद्ध सदैव पार्वती पुत्र ऋणनाशं करो तो मे शशिना कांतिवृद्ध्यथ पूजि गणनायक सद पार्वती पुत्र ऋणनाशं करो तो मे पालनाय च तपसा विश्वामित्रेण पूजिता सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् स्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुनीयात् भूतप्रेतपि साचानां नाशनं ना स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकसिप्पादीनां वधार्ते विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमेरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमेरितं लक्षमावर्तनात् सम्यक् वाञ्छितं फलमापुनीयात् भूतप्रेतपि साचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्र ऋणनाशं करो तो मे हिण्यकशिप्वादीना वधार्ते विष्णुनार्चिता सदैव पार्वती पुत्र ऋणनाशं करो तो मे महिष्य वधे दिव्या गणनाथ प्रपूजि सदैव पार्वती पुत्र ऋणनाशं करो तो तारकस्य बधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणना शङ्करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणना शङ्करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमिरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुनीयात् भूतप्रेतपि नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकसिप्दीनां वधारते विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनाकान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फणन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः मन्त्रो यथा ॐ गणेशं ऋणं छिन्धि वरेण्यं हुं नमः फाट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् क्षणमासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यग् वाञ्छितं फलमापुन्यात् भूतप्रेतपि साचानां नाशनं स्मृतिमात्रतः श्री कृष्ण यामल तंत्रान्तर्गतम ऋण हरण गणपति स्त्रोत्र संपूर्णम प्रिय दर्शकों सभी प्रकार के ऋणों का नाश करने वाला महाशक्तिशाली भगवान गणेश जी का यह स्त्रोत्र आप आज के दिन श्रवण करें आपको लाभ अवश्य प्राप्त होगा और हमारे चैनल को भी सब्सक्राइब करें वीडियो शेयर करें एवं आगामी वीडियो की सूचना पाने के लिए बेलाइकन के बटन को अवश्य दबाएँ मिलते हैं अगले वीडियो में जय श्री गणेश